जगद्वाचित्वाधिकरणम् इति आरभ्यते। तत्र कौशीतकीब्राह्मणे विद्यमानः संवादः। तत्रत्यम् एकं विषयवाक्यं स्वीक्रियते। कौशीतकीब्राह्मणं पूर्वं प्रतर्दनाधिकरणे तत्रत्य तृतीयाध्यायः परिशीलितः। इदानीं तत्रैव चतुर्थाध्याये एका आख्यायिका आगच्छति। अजातशत्रुसंवादरूपा आख्यायिका। बालाकिः इति कश्चित् ब्राह्मणः अजातशत्रुं प्रति संवादार्थं ब्रह्मविषये विचारार्थं गच्छति। अजातशत्रु इति काशीराजः तं प्रति गत्वा ब्रह्म ते ब्रवाणि इति प्रतिज्ञां करोति। त्वां ब्रह्म बोधयिष्यामि इति। सः सन्तुष्टः सन् उच्यताम् इति अनुमतिं ददाति। तदनुसारेण एते वक्तुं एषः बालाकिः वक्तुम् आरभ्य अन्यान् अनेकान् पदार्थान् उक्त्वा ब्रह्मविषये अनुक्त्वा स्वकीयम् उपन्यासम् उपसंहरति। तदानीम् अजातशत्रुरेव स्वयं तं प्रतिबोधयति, एवं न, त्वया ब्रह्म वदिष्यामि इत्युक्त्वा आरभ्य तद् अनुक्त्वा अन्यत्र उपसंहृतं किल, तर्हि कथम् अवगन्तव्यम् इति स्थिते यो वै बालाक एतेषां पुरुषाणां कर्ता यस्य वा एतत् कर्म स वेदितव्यः इति उपदिशति। इदम् उपदेशवाक्यम् अस्माकं विषयः। यो वै बालाक, हे बालाके इति सम्बोधनं। बालाकाये तेषाम् इति आगच्छति। अनन्तरं यलोपः। बालाक, यो वै बालाक, हे बालाके एतेषां पुरुषाणां त्वया उक्तानाम् उपन्यस्तानां पुरुषाणां सर्वेषां यः कर्ता यस्य वै तत्कर्म स वेदितव्यः इत्यस्ति। इदम् अत्र परमात्मा उच्यते इति वक्तव्यम्। एतावद्दूरं मया उक्तम्। इदानीं वस्तुगत्या तावद्दूरम् उक्तं चेत् प्रायेण निर्णयः एव भविष्यति। परन्तु किञ्चित् आच्छाद्य अत्र पूर्वपक्षः कर्तव्यः। इदमेकं वाक्यम् उपलभ्य पूर्वपक्षः क्रियते। तत्र किं जीवो वेदितव्यत्वेन उपदिश्यते उत मुख्यः प्राणः उत परमात्मा इति विषयः संशयः। अत्र वेदितव्यत्वेन स वेदितव्यः इत्यत्र वेदितव्यत्वेन उपदिष्टः किं जीवो वा अथवा मुख्यः प्राणः। मुख्यप्राणो नाम पञ्चवृत्तिः प्राणः इति सः वा। अतः मुख्यप्राणः इति किमर्थम् उच्यते इत्युक्ते इन्द्रियेष्वपि प्राणशब्दप्रयोगात् तेषां प्राणशब्दबोध्यत्वमस्ति, परन्तु मुख्यप्राणः इति इन्द्रियव्यावृत्त्यर्थम् उच्यते। अथवा परमात्मा इति संशयः। किं तावत् प्राप्तं प्राणः इति कुतः? यस्य वा एतत् कर्म इति श्रवणात्। अत्र कर्मशब्दः वर्तते। तदादाय सन्देहः उत्थापनीयः। यस्य वा एतत् कर्म इत्यस्ति। कर्म इति शब्दस्य उभयत्र रूढिः। एकं तु परिस्पन्दात्मके चलनात्मके पदार्थे वैशेषिकोक्ततृतीयपदार्थः कर्म इत्युक्ते चलनात्मकं कर्म, तदपि कर्मशब्दस्य वाच्यार्थः। अन्यच्च अदृष्टम्। आम्, कर्मशब्देन अदृष्टमपि शक्त्या उच्यते पुण्यपापे। एवम् आम् आम्, कर्मशब्देन उच्यते। तर्हि तदादाय संशयः। इदानीं जीवकोटिः उत्थापनीया, प्राणकोटिश्च उत्थापनीया। पश्यन्तु, यस्य वा एतत् कर्म इति श्रवणात् परिस्पन्दलक्षणस्य च कर्मणः प्राणाश्रयत्वात्। प्रथमतः परिस्पन्दलक्षणं कर्म स्वीकुर्मः। कर्तुरीप्सितमं कर्म इति पाणिनीयशास्त्रे पारिभाषिकं। तत्र रूढिर्न सा पारिभाषिकं कर्मकारकम् इत्यर्थे कर्मपदं पारिभाषिकम् इति वक्तव्यं। ते तु यौगिकीं व्युत्पत्तिं वदन्ति, तदन्यत्। क्रियते इति कर्म इति, क्रियते इति कर्म इति अस्तु यौगिकार्थः, रूढिस्तु नास्ति, रूढिस्तु नास्त्येव। परिस्पन्दलक्षणस्य च कर्मणः प्राणाश्रयत्वात्। एवञ्च परिस्पन्दलक्षणं यदि कर्म स्वीक्रियते तर्हि तत् प्राणम् आश्रित्य एव भवति। प्राणं विना अस्माकं परिस्पन्दो न भवति इति। वायुं विना लोके किमपि न स्पन्दते। प्राणः इति वायुसामान्यं स्वीक्रियताम्।
यतः प्राणः इति विशिष्य यदि वक्तव्यं तर्हि जन्तूनामेव तदपेक्षते। सामान्यतः वायुः इति स्वीकुर्मश्चेत् यत्र कुत्रापि परिस्पन्दस्तु वायुनिमित्तः इति कृत्वा परिस्पन्दलक्षणस्य च कर्मणः प्राणाश्रयत्वात् वाक्यशेषे च अथास्मिन् प्राण एव एकधा भवति इति प्राणशब्ददर्शनात् अत्र वाक्यशेषोऽपि प्राणस्य ग्रहणे अनुकूलः। तत्र वाक्यशेषे सुषुप्तिप्रतिपादनकाले प्राण एव एकधा भवति, अन्यत् सर्वं निर्व्यापारं भवति सुषुप्तौ, प्राण एव एकः सञ्चरति इति प्रतिपादनमस्ति। तेनापि प्राणः अत्र ग्रहीतुं शक्यते। प्राणशब्दस्य च मुख्ये प्राणे प्रसिद्धत्वात् रूढिश्च अस्ति। ये च एते पुरस्तात् बालाकिना आदित्ये पुरुषश्चन्द्रमसि पुरुषः इत्येवमादयः पुरुषाः निर्दिष्टाः, तेषामपि भवति प्राणः कर्ता। तदपि योजनीयं खलु, एतेषां पुरुषाणां कर्ता इति कथम् इत्युक्ते पूर्वम् आदित्ये पुरुषः चन्द्रमसि पुरुषः इत्येवम् अनेके देवताविशेषाः अनेन उपन्यस्ताः वर्तन्ते। अनेकान् देवताविशेषान् उक्त्वा अयम् उपसंहृतवान् इत्येव तस्य दोषः। अस्तु, उपसंहृत्य इदानीं नूतनः कः उच्यते, अनेन उपदिश्यमानः कः इति विचारः। अजातशत्रुणा उपदिश्यमानः कः इत्युक्ते बालाकिना उक्तानां पुरुषाणां कर्ता। बालाकिना उक्ताः पुरुषाः के? आदित्यादि देवताविशेषाः। तर्हि तेषां कर्ता प्राणः इति कथं सङ्गच्छते इति चेत् तत्र श्रुतिबलात् तथा वक्तव्यम् इति योजनं क्रियते। ये निर्दिष्टाः पुरुषाः तेषामपि भवति प्राणः कर्ता। कथं? प्राणावस्थाविशेषत्वात् आदित्यादिदेवतात्मनां कथम एको देव इति प्राण इति स ब्रह्मेत्याचक्षते। तत्र हिरण्यगर्भस्यैव एते तस्य सर्वदेवतात्मकत्वात् अथवा परमात्मनः इत्येव भवतु, तस्य सर्वदेवतात्मकत्वं प्रतिपादितम् इति कृत्वा तथा मास्तु। हिरण्यगर्भ एव ग्राह्यः, प्राणात्मा समष्टिभूतः, स एव अस्य कर्ता, सूत्रात्मा, सोऽपि प्राणात्मकः इति एवं रीत्या किञ्चित् कल्पनं कृत्वा वक्तव्यं श्रुत्यन्तरप्रसिद्धेः इति एकः पूर्वपक्षे एकः पक्षः उपन्यस्तः। प्राणकर्ता इति कथञ्चित् योजयितुं शक्यते। श्रुतिप्रसिद्धिबलात् प्राण एव एतेषां पुरुषाणां कर्ता, प्राणस्यैव अवस्थाविशेषत्वात् आदित्यादीनाम् इत्यादाय योजनं क्रियते। प्राणस्यैव अवस्थाविशेषत्वात् देवतानाम् इति प्राणशब्देन हिरण्यगर्भस्य ग्रहणे तथा कृत्वा योजनीयम्। अथवा जीवो वा अयम् इह वेदितव्यत्वेन उपदिश्यते, जीवपक्षः उत्थाप्यते। न हिरण्यगर्भः उच्यते, प्राणात्मकः सः उच्यते इति आयाति। अथवा तथा मास्तु, हिरण्यगर्भत्वेन रूपेण पञ्चवृत्तिः वायुप्राणः उच्यते इति तथा वक्तव्यम्। एवम्, अन्यथा हिरण्यगर्भो वा इति पक्षः अन्यः स्यात्, तथा न। एवं रीतिरस्ति दृष्टा खलु, अव्यक्तत्वेन शरीरम् उच्यते इति, मायात्वेन उच्यते, एवं किञ्चित् कर्तव्यम्। अयमेकः पक्षः। अपरः पक्षस्तु जीवो वा अयम् इह वेदितव्यत्वेन उपदिश्यते। जीवो वा अयं स वेदितव्यः इति उच्यते। तर्हि जीवस्य कथं, जीवस्य इदं सर्वं कर्म भवति वा इत्युक्ते, यो वै बालाक एतेषां पुरुषाणां कर्ता यस्य वै तत्कर्म स वेदितव्यः इत्यस्ति। जीवस्यापि इदं युज्यते इति वक्तव्यं। तस्यापि धर्माधर्मलक्षणं कर्म शक्यते श्रावयितुं यस्य वा एतत् कर्म इति। धर्माधर्मादिलक्षणं कर्म पूर्वोक्तरीत्या कर्मशब्दस्य पुण्यपापयोरपि रूढत्वात् तस्य ग्रहणे तत् अस्य वर्तते। धर्माधर्माख्यं कर्म कस्य? जीवस्यैव इति जीवपक्षः लभ्यते। अस्ति कर्मणा पितृलोकः इत्युक्ते कोऽर्थः? पुण्येन इति खलु, पुण्येन इति साक्षात्। तदपि उभयत्र शक्तिरस्ति, उभयत्र शक्तिरस्ति। क्रियमाणं चेष्टात्मकमपि तत् कर्म, तज्जन्यम् अदृष्टमपि कर्म। मम कर्मवशात् एवं जातं, मम तदपि ग्रहीतुं शक्यते, परन्तु मध्ये विद्यमानम् अपूर्वमपि ग्रहीतुं शक्यते इति। तद् ग्रहीतुं न शक्यते इति नास्ति, उभयं ग्रहीतुं शक्यते। रूढिरेव अस्ति।
सर्वदेवतात्मकः सः इति कृत्वा एवं यस्य वै तत्कर्म इति सोऽपि भोक्तृत्वात् भोगोपकरणभूतानां पुरुषाणां कर्ता उपपद्यते तदपि सङ्गच्छते सः भोक्ता खलु भोक्ता चेत् अदृष्टद्वारा सर्वेषां कर्ता सः भवति जीवस्यापि अदृष्टद्वारा सर्वकर्तृत्वमस्ति इति वाक्यशेषे च जीवलिङ्गम् अवगम्यते जीवलिङ्गं च अस्ति वाक्यशेषे यत् कारणं वेदितव्यतया उपन्यस्तस्य पुरुषाणां कर्तृवेदनाय उपात्तं वेदनाय उपेतं बालाकिं प्रति बुबोधयिषुः अजातशत्रुः अत्र किं करोति इदानीं कारणं न यस्मात् यत् कारणम् इत्युक्ते यस्मात् कारणात् इत्यर्थः अत्र लिङ्गं प्रतिपाद्यते इदानीं वेदितव्यतया उपन्यस्तस्य पुरुषाणां कर्तुः वेदनाय वेदितव्यतया स वै वेदितव्यः इति कश्चित् वेदितव्यतया उपन्यस्तः स च पुरुषाणां कर्ता इति च उक्तं तस्य प्रतिबोधनाय तस्य तं बोधयितुं बुबोधयिषया बालाकिः किं करोति अजातशत्रुः किं करोति इत्युक्ते एकां परीक्षां प्रदर्शयति सुप्तं पुरुषम् आमन्त्र्य सुप्तं कञ्चन पुरुषम् आमन्त्र्य हे देवदत्त इत्येवम् आहूय मया एकं वक्तुं विस्मृतं ह्यः अन्ते एकं पदं प्रविष्टं खलु पूर्णके लवितरी इत्यस्ति अस्ति खलु तस्य कोऽर्थः इति मया न ज्ञायते इत्युक्तं तद् किं नामधेयमिति कस्यचित् न देवदत्तः इति उच्यते खलु अस्माभिः उदासीनस्य नामधेयस्य लवितुः नामधेयं पूर्णके लवितरी देवदत्ते लवितरी इत्युच्यते चेत् अस्माकं प्रश्नो न भवति तत्स्थाने प्रयुक्तं पदमिति उच्यते अस्तु नामधेयं तावदेव इदानीं कञ्चन सुप्तं पुरुषं प्रबोधयितुं यत्नः कृतः पुरुषान् आमन्त्र्य तर्हि आमन्त्रणशब्दं सः शृणोति वा हे देवदत्त इत्युक्ते सः न शृणोति पुरुषान् सुप्तं पुरुषम् आमन्त्र्य आमन्त्रणशब्द अश्रवणात् प्राणादीनाम् अभोक्तृत्वं प्रतिबोध्य तत्र किं कृतम् अत्र प्राणो न प्रतिपादनीयः इति इदानीम् आगतं प्राणपक्षं खण्डयित्वैव जीवपक्षः उत्थाप्यते अस्मिन् अधिकरणे प्राणपक्षस्तु कथञ्चित् योजयितुं शक्येत परन्तु जीवपक्षस्तु वर्तते अत्र सुषुप्तिकाले प्राणाः वर्तन्ते परन्तु प्राणानां भोक्तृत्वं नास्ति इति ज्ञायते यदि प्राणानां भोक्तृत्वं स्यात् तर्हि प्राणाः सुषुप्तिकाले जागरूकाः वर्तन्ते अस्य आमन्त्रणशब्दं न शृण्वन्ति यदि प्राणानां भोक्तृत्वं स्यात् तर्हि अस्य आमन्त्रणशब्दं प्राणाः शृणुयुः प्राणास्तु न शृण्वन्ति इत्येवं प्राणवैलक्षण्यं प्रतिपाद्य इतः परं सः उत्थापनीयश्चेत् किं कर्तव्यं यष्टिघातोत्थापनात् यष्टिघातेन दण्डेन ताडयित्वा इदानीम् उत्तिष्ठति तर्हि दण्डेन ताडिते सति यष्टिघातोत्थापनात् तर्हि यष्टिघातेन यदा यष्टिघातः यदा क्रियते तदा झटिति उत्तिष्ठति इदानीम् आमन्त्रणे कृते अवगच्छति तर्हि कः यः उत्थितः सुषुप्तिकाले प्राणे प्रवर्तमाने अपि आह्वानशब्दं शब्दस्य श्रवणम् आह्वानशब्दं आह्वानं न शृणोति यष्टिघाते सति उत्तिष्ठति सः कः इत्युक्ते स एव इदानीं वेदितव्यः इत्युक्तम् एवञ्च किं भवति भोक्ता जीवः इति प्राप्तं भोक्ता सुप्तः आसीत् अतः आमन्त्रणं एवं सः इदानीं दण्डघातेन दुःखम् अनुभूय उत्थितवान् तर्हि सुखदुःखादीनां भोक्ता इदानीम् उत्थितः सः एतावत्पर्यन्तं सुप्तः आसीत् एतावत्पर्यन्तं सः सुप्तः तर्हि यष्टिघातेन यः उत्थापितः सः वेदितव्यः शक्यते
एवं विषयज्ञानं नास्ति इत्येव। एवम् अभिमानः कस्य शरीरस्य खलु नामधेयम् अभिमानी खलु भोक्ता तन्न इदानीं सत्यं वाक्यशेषगतं लिङ्गं कस्य अनुकूलम् इति विचारः क्रियते। वाक्यशेषगतं लिङ्गं कस्य अनुकूलम् इति विचारः क्रियते। जीवपक्षस्य अनुकूलम् इति इदं लिङ्गम्। अन्यत् लिङ्गं प्राणस्य वर्तते, इदं लिङ्गं जीवपक्षस्य अनुकूलं। प्राणविषये लिङ्गं नास्ति इति न, सः पक्षः अस्तु, इदं लिङ्गं तु जीवपक्षस्य अनुकूलं। कुतः इत्युक्ते जीवो नाम भोक्ता इत्यर्थः। सः सुप्तः आसीत्, तस्मात् अस्य आह्वानं न श्रुतं। भोक्ता नाम अभिमानी, शरीराभिमानी। शरीराभिमानवशात् खलु वयम् अस्माकं नामधेये श्रुते अभिमुखी भवामः। प्राणस्य यदि शरीराभिमानः स्यात्, स्थूलशरीराभिमानः स्यात्, तर्हि स एव भोक्ता स्यात्। स तु प्रवर्तमानोपि आह्वानशब्दं न शृणोति इत्युक्ते सः भोक्ता न, तस्य तु शरीराभिमानो नास्ति इति निश्चितम्। अयं तु इदानीम् उत्तिष्ठन् क्रोधेन उत्तिष्ठति दण्डघाते कृते, तर्हि शरीराभिमानो वर्तते इति ज्ञायते। शरीरस्य ताडनं कृतं चेत् सः क्रोधेन उत्तिष्ठति, किमर्थं शरीराभिमानवशात् इति। सः शरीराभिमानी वेदितव्यः इति ज्ञायते। कः सः? जीवः इति। एवं रूपेण परीक्ष्यमाणे इदं लिङ्गं जीवपरम् इति जीवस्य उपस्थापकम् इति अवगन्तुं शक्यते इति बोधयति। तथा परस्तादपि जीवलिङ्गम् अवगम्यते, इतोपि जीवलिङ्गं वर्तते इति। तद्यथा श्रेष्ठी स्वैर्भुङ्क्ते यथा वा स्वाश्रेष्ठिनं भुञ्जन्ति एवम् एव एष प्रज्ञात्मा एतैरात्मभिर्भुङ्क्ते एवमेव एते आत्मानः एतमात्मानं भुञ्जन्ति इति। परस्परभोज्यभोजकभावः उक्तः। श्रेष्ठी इत्युक्ते प्रभुः, स्वैः इत्युक्ते तदीयैः भृत्यैः उपकारं प्राप्य जीवति। श्रेष्ठिनः सकाशात् तेऽपि उपकारं प्राप्य जीवन्ति इति परस्पर उपकार्य उपकारकभावः। अयमेव परस्परं भोज्यभोजकभावः अस्ति। श्रेष्ठिनः प्रभोः सकाशात् तेषाम् उपकारः, तेषां सकाशात् अस्य उपकारः इत्येवं परस्परं ते यथा जीवन्ति तथा एष प्रज्ञात्मा एतैरात्मभिर्भुङ्क्ते एतमेव आत्मानं एवमेव एते आत्मानः एतमात्मानं भुञ्जन्ति इति भोज्यभोजकभावेन उपस्थापित केचन आत्मानः उपस्थाप्यन्ते। ते के भवन्ति? जीवा एव भवन्ति, न तु परमात्मा। परमात्मनस्तु जीवकृतेन सेवादिना न हि कश्चित् प्राप्तव्यो वर्तते नित्यतृप्तत्वभङ्गापत्तेः। तस्मात् अत्र भोज्यभोजकभावप्रतीत्या अपि जीव एव ग्राह्यः इति प्रतीयते इति पूर्वपक्षिणाम् आशयः। प्राणभृत्वाच्च जीवस्योपपन्नं प्राणशब्दत्वं। प्राणशब्देन कथं वक्तव्यः सः जीवः? ईषल्लक्षणा कर्तव्या। प्राणभृतः, प्राणभृत् इति वक्तव्ये प्राणः इति। प्राणभृति प्राणशब्दः उपचारेण प्रयुज्यते इत्युच्यते चेत् तदपि सङ्गतम्। एवं जीवप्राणधारणे इत्येव। तर्हि जीवस्य उपपन्नं प्राणशब्दत्वं। तस्मात् जीवमुख्यप्राणयोः अन्यतरः इह ग्रहणीयः। जीवस्यापि लिङ्गं वर्तते, मुख्यप्राणस्यापि लिङ्गं वर्तते, तद्वदेव तत्र यथा तथैव अत्रापि। तत्र इतोपि देवतालिङ्गमपि अस्ति, तदत्र नास्ति। प्रदर्दनाधिकरणे देवतालिङ्गमपि अधिकमासीत्, तदत्र नास्ति। इन्द्रलिङ्गं तदत्र नास्ति। तस्मात् जीवमुख्यप्राणयोः अन्यतरः इह ग्रहणीयो न परमेश्वरः तल्लिङ्ग अनवगमात्। परमेश्वरस्य न एकमपि लिङ्गमस्ति, अयमपि विशेषः ततः अपेक्षया। तत्र परमेश्वरस्यापि लिङ्गानि आसन्, अत्र परमेश्वरस्य एकमपि लिङ्गं नास्ति इति कृत्वा पुनः विचारः। एवं प्राप्ते ब्रूमः परमेश्वर एवायम् एतेषां पुरुषाणां कर्ता स्यात्, कस्मात् उपक्रमसामर्थ्यात्। तदा इदानीम् उत्थापितम् उपक्रमः कथम् अस्ति इति पश्यन्तु इति। इह हि बालागिः अजातशत्रुना सह ब्रह्मते ब्रवाणि इति संवदितुम् उपचक्रमे ब्रह्मविषये संवादं करिष्यामः इति उपक्रमं कृतवान्। स च कतिचिद् आदित्याद्यधिकरणान् पुरुषान् अमुख्यब्रह्मदृष्टिभाजः
उक्त्वा तूष्णीं बभूव। पश्यन्तु आदित्याद्यधिकरणान् आदित्यादिषु विद्यमानान् अभिमानिदेवताविशेषान् अमुख्यब्रह्मदृष्टिभाजः अमुख्यब्रह्म विषयकदृष्टिविषयान् उपासनाविषयान् उपासनया विषयीकर्तुं योग्यान् उक्त्वा तेषां प्रतिपादनं कृत्वा तूष्णीं बभूव। तम् अजातशत्रुः उपहसति इदानीं मृषा वै खलु मां संवदिष्ठा ब्रह्मते प्रब्रवाणि इति। त्वया ब्रह्मब्रवाणि इति व्यर्थं खलु उक्तम् इति ब्रह्मब्रवाणि इति प्रतिज्ञां कृत्वा तदेकम् उक्त्वा अन्यत् सर्वं वदति इत्युक्ते मृषा खलु त्वया प्रतिज्ञा कृता इत्येवम् अमुख्य ब्रह्मवादितया अपोद्य ब्रह्मवादी इति उक्त्वा आगत्य अमुख्यब्रह्मैव त्वया उक्तमिति तस्य पक्षान् सर्वान् अपोद्य निराकृत्य तत्कर्तारम् अन्यं वेदितव्यतया उपचिक्षेप। तेन उपस्थापितानां सर्वेषां कर्ता अन्यो वर्तते स एव परमात्मा स एव वेदितव्यः इत्येवं तत्कर्तृतया वेदितव्यतया च परमात्मा उपस्थाप्यते। कर्ता वेदितव्यतया उपस्थाप्यते। एवं स्थिते सः परमात्मा एव भवितुमर्हति इति अभिप्रायः। एवं तथा जातम्। एवञ्च लिङ्गं नास्ति इति न, इदमेव लिङ्गमिति एवं परीक्ष्यमाणे इदं परमात्मलिङ्गं भवति। आम् सत्यं सत्यम् एवं तथैव अनित्यत्वेन निन्दित्वा यद् उच्यते तद् अनित्यं न भवेत् खलु तद्वदेव। अन्यथा इदं निन्दावाक्यं तदर्थं मृषा खलु मयि संवदिष्ठा एतत् किमर्थं वक्तव्यं। यदि ब्रह्मैव तेन उक्तं स्यात् तर्हि सत्यमेव उक्तं मृषात्वं नास्ति। तस्मात् मृषा खलु संवदिष्टाः इति प्रत्याख्यानम् अनन्तरं तत् कर्तृत्वेन उपदेशश्च परमात्मनि सङ्गच्छते इत्येवं योजनं। मृषा वै खलु मा संवदिष्ठा ब्रह्मते ब्रवाणि इत्यमुख्यब्रह्मवादितया अपोद्य तत्कर्तारम् अन्यं वेदितव्यतया उपचिक्षेप। यदि सोऽप्यमुख्यब्रह्मदृष्टिभाक् स्यात् अजातशत्रुणा उच्यमानमपि यदि किमपि मुख्यं ब्रह्म न स्यात् उपनिषद्वेद्यं ब्रह्म न स्यात् तर्हि उपक्रमो बाध्येत। तस्मात् परमेश्वर एवायं भवितुमर्हति। एवञ्च उपक्रमबलादेव अत्र निर्णयः। उपसंहारोऽपि न दृष्टः, उपक्रमबलादेव निर्णयः भवितुमर्हति। कर्तृत्वञ्च एतेषां पुरुषाणां न परमेश्वरादन्यस्य स्वातन्त्र्येण अवकल्पते। स्वातन्त्र्येण कर्तृत्वं मुख्यं स्वातन्त्र्यं तस्यैव। अन्येषां तु अदृष्टद्वारा कर्तृत्वं नाम तत् स्वातन्त्र्येण कर्तृत्वं न। स्वातन्त्र्येण कर्तृत्वं बुद्धिपूर्वकं कर्तृत्वम्। अदृष्टद्वारा कर्तृत्वं स्वातन्त्र्येण कर्तृत्वं न इत्यस्य अर्थः कः। मुख्यं कर्तृत्वं स्वतन्त्रं कर्तृत्वं स्वतन्त्रकर्ता इत्यस्ति खलु। सकलकारकप्रयोक्तृत्वम् अपेक्षते बुद्धिपूर्वकं प्रयोक्तृत्वं यस्य इदमेव स्वातन्त्र्यं नाम। स्वतन्त्रकर्ता इत्यत्रापि इतरकारक अप्रयोज्यत्वे सति स्वेतर सकलकारकप्रयोक्तृत्वं स्वातन्त्र्यं तत्र परिष्क्रियते स्वतन्त्रकर्ता इत्यत्र। तर्हि बुद्धिपूर्वकम् एव इदं सम्भवति। बुद्धिपूर्वकम् इति तत्र निवेशो नावश्यकः। यदि प्रयोक्तृत्वं वक्तव्यं तर्हि बुद्धिं विना न भवति, ज्ञात्वा प्रयोक्तव्यं खलु। अप्रयुक्तत्वम् अथवा अप्रयोज्यत्वं नाम कुलालः कटस्य स्वतन्त्रकर्ता खलु। तस्य या कृतिः सा अन्यैः कारकैः न उत्पादिता। अस्य कृतिः प्रथमतो जायते प्रयत्नः, तदनन्तरम् अन्यानि कारकाणि तत्र दण्डचक्रादीनि व्यापारवन्ति भवन्ति। एवञ्च प्रथमतः किमपेक्षते, इतः परम् आरभामहे इत्युक्ते किं तस्य चेष्टा खलु प्रथमतः अपेक्षते, कृतिर्वा चेष्टा वा अपेक्षते। ततः परम् अन्यत् सर्वं व्यापारवद् भवति इति इदम् अपेक्षते। तर्हि बुद्धिपूर्वक एव कश्चित् कर्ता मुख्यकर्ता वक्तव्यः। जीवस्य बुद्धिर्वर्तते परन्तु जगत्सर्जनविषये बुद्धिर्नास्ति। तस्य भोग्यं किम् इति सः न जानाति। एवं खलु। तस्मात् एतेषां पुरुषाणां सर्वेषां अदृष्टद्वारा कर्तृत्वं नाम बुद्धिपूर्वकं कर्तृत्वं न। अतः
स्वातन्त्र्येण इदं परमात्मन्येव अवकल्पते। यस्य वा एतत् कर्म यस्य वै तत् कर्म इत्यपि नायं परिस्पन्दलक्षणस्य धर्माधर्मलक्षणस्य वा कर्मणो निर्देशः। अत्र परिस्पन्दलक्षणस्य कर्मणः निर्देशः इति एकः पक्षः, धर्माधर्मलक्षणस्य कर्मणः अदृष्टं मया उक्तं खलु उभयत्र शक्तिरस्ति इति। तयोरन्यतरस्य निर्देशः इति उक्तं, तद् न। तयोरन्यतरस्यापि अप्रकृतत्वात् असंशब्दितत्वाच्च तयोर्द्वयोरपि अत्र प्रकृतत्वं नास्ति, शब्दप्रतिपादित्वं च नास्ति। तर्हि किं कर्तव्यम् इति चेत् अन्यदेव किञ्चित् ग्राह्यम् इति। योगेन अत्र अर्थो ग्राह्यः, अत्र योगेन अर्थो गृहीतः। यथा सः न्यायः अस्य अधिकरणस्य न्यायः। वदामि अत्र यथा अस्माकं म्यूट् कर्तव्यं, कुतश्चित् शब्दः श्रूयते। गतं म्यूट् जातं। पश्यतु, यथा अपशूद्राधिकरणे यौगिकार्थ एव विवक्षितः इत्यत्र लिङ्गं दर्शितं। शुचा द्रवती इति शूद्रः, यथा तस्य जातिशूद्रत्वं नास्ति इति लिङ्गेन निश्चिते सति इतः परं किं कर्तव्यं? शूद्रशब्दस्य जातिविशेषे रूढी, तां रूढिं परित्यज्य खलु शुचा द्रवती इति यौगिकार्थः स्वीकृतः। तत्र रूढिर्ग्रहीतुं न शक्यते इत्यत्र लिङ्गं प्रमाणं वर्तते। योगो ग्रहीतुं शक्यते इत्यत्रापि प्रमाणं वर्तते। कुतः? सः स्वकीयां निन्दां श्रुत्वा शोकः उत्पन्नः, शुगस्य उत्पन्नः, शोकं प्राप्य धावितवान्, धावित्वा आगच्छति इति कृत्वा यौगिकार्थे तात्पर्यग्राहकं वर्तते, रूढ्यर्थो न ग्राह्यः इत्यत्रापि तात्पर्यग्राहकं वर्तते इति कृत्वा रूढ्यर्थः त्यक्तः। एवं रूढ्यर्थत्यागे एकं कारणम्। अत्र तु किं जातं? रूढ्योः कलहे योगस्य समुन्मेषः एकः न्यायः। रूढ्योः कलहो नाम रूढ्यर्थग्रहणे विनिगमनाविरहः इत्युक्ते सत्यं कर्मशब्दस्य परिस्पन्दलक्षणे कर्मणि अदृष्टे च रूढिरस्ति, परन्तु अत्र परिस्पन्दलक्षणं ग्राह्यं वा इदं ग्राह्यं वा इत्यत्र किमपि नियामकं नास्ति, तत्र लिङ्गं वा किमपि नास्ति इति स्थिते उभयमपि परित्यज्य अन्यदेव यौगिक एव अर्थो गृह्यते। यौगिकः अर्थः कः? क्रियते इति कर्म। क्रियते इति कर्म इत्युक्ते क्रियमाणम् इत्यर्थः। क्रियमाणं कार्यम् इति लभ्यते। कार्यं कृतिविषयः अथवा कृतिजन्यः, कृतिविषयः इति वा भवतु कृतिजन्यः इति वा भवतु, कार्यम् इत्यर्थः। क्रियमाणं समस्तं जगत् गृह्यते, कर्तुं योग्यं। सापि गृह्यते, परन्तु परिस्पन्दलक्षणं कर्मैव गृह्यते इति न, जगत् समस्तं गृह्यते इदानीं कर्मशब्देन। सिद्धान्ते यस्य वा एतत् कर्म इत्युक्ते एतत् उपस्थितं समस्तं जगत्। यस्य कर्म इत्युक्ते यस्य कार्यं, यस्य क्रियमाणं, क्रियमाणम् इति कर्म, क्रियते इति कर्म। अवश्यं भवति। क्रियापि जन्यपदार्थमात्रस्य सङ्ग्रहो भवति इति वदामि। जन्यमात्रं गृह्यते, जन्यं समस्तं गृह्यते। क्रिया इति सङ्कोचः किमर्थं? क्रिया वा भवतु, द्रव्यं वा भवतु, गुणो वा भवतु, यत्किञ्चित् भवतु, जन्यमात्रं गृह्यते कर्मशब्देन सिद्धान्ते। यौगिकार्थस्तु तथैव सङ्कोचमानाभावात् जन्यमात्रं गृह्यते। तेन कः उपयोगः? जन्यमात्रस्य स्वतन्त्रकर्ता इति परमेश्वरः लभ्यते इति।
केवलं परिस्पन्दलक्षणस्य इति न। जन्यमात्रस्य समस्तस्य जगतः स्वतन्त्रः कर्ता इत्युक्ते परमेश्वरे इदं प्रसिद्धम् उपनिषत्सु इति सः गृह्यते इति लभ्यते। असंशब्दितत्वाच्च नापि पुरुषाणाम् अयं निर्देशः एतेषां पुरुषाणां पश्यन्तु असंशब्दितत्वाच्च इत्यस्य व्याख्यानं नापि पुरुषाणाम् अयं निर्देशः। अत्र पूर्वं ये पुरुषाः उक्ताः तेषाम् अयं निर्देशो नास्ति। न तत् असंशब्दितत्वाच्च इत्यस्य व्याख्यानमिति न, तत् पृथक् हेतुः तावदेव। इदम् अन्यत् पुरुषाणां पूर्वोक्तानां बालाकिना उक्तानाम् आदित्यादिपुरुषाणाम् एव पुनर्निर्देशः अयम् इति न वक्तुं शक्यते। एतेषां पुरुषाणां कर्ता इत्येव तेषां निर्दिष्टत्वात् ते पूर्वोक्ताः ये पुरुषाः तेषामपि अयं कर्ता इत्युक्ते तदपेक्षया विलक्षणः इति ज्ञायते। एवम् एवं लिङ्गवचनविगानाच्च लिङ्गवचनवैपरीत्यञ्च भवति। यस्य वा एतत् कर्म इत्युक्ते एतत् कर्म इति नपुंसकलिङ्गे प्रयोगः, पुरुषाः इति पुल्लिङ्गे प्रयोगः। तस्मात् लिङ्गवचन तत्र पुरुषाः बहवः सन्ति। अत्र तु यस्य एतत् कर्म इति न कर्म इत्येवं पुरुषो गृह्यते इति न वक्तुं शक्यते, तदपेक्षया विलक्षणः गृह्यते। नापि पुरुषविषयस्य करोत्यर्थस्य क्रियाफलस्य वा अयं निर्देशः। पुरुषविषयस्य करोत्यर्थस्य क्रियाफलस्य वा केवलम् अयं निर्देशः। पुरुषविषयस्य करोत्यर्थस्य इत्यत्र रत्नप्रभायां पुरुषोत्पादकस्य कर्तुर्व्यापारः करोत्यर्थः उत्पादनं तस्य फलं पुरुषजन्म तदन्यतरवाची कर्मशब्दः अस्तु इत्यत आह नापीति इति। पुरुषस्य उत्पत्त्यनुकूलव्यापारः, एते पुरुषाः उत्पन्नाः खलु, तेषाम् उत्पत्त्यर्थं यो व्यापारः तावन्मात्रं गृह्यते इत्यपि न। अथवा तद्व्यापारस्य फलं तेषां जन्म तावन्मात्रं क्रियते इति कर्मशब्देन गृह्यते इति नास्ति। किमपि न, सङ्कोचो मास्तु इति। कोऽपि सङ्कोचः न कर्तव्यः शब्दस्य, शब्दार्थसङ्कोचो मास्तु तदुच्यते। नापि पुरुषविषयस्य करोत्यर्थस्य क्रियाफलस्य वा अयं निर्देशः कर्मशब्देन निर्देशः। कर्तृशब्देनैव तयोरुपात्तत्वात् इत्युक्ते एतेषां पुरुषाणाम् अयं कर्ता भवति इत्युक्तं खलु। इतः परं तदेव यस्य वा एतत् कर्म इति पुनरुक्तिः मास्तु, पुनरुक्तिपरिहारः कर्तव्यः। वाक्यं मूलवाक्यं पश्यतु, विषयवाक्यं यो वै बालाक एतेषां पुरुषाणां कर्ता एतेषां पुरुषाणां यः कर्ता एतेषां त्वया उक्तानां पुरुषाणां यः कर्ता यस्य वै तत् कर्म इत्युक्ते तदेव पुनः उच्यते इति। एतेषां पुरुषाणाम् अयं कर्ता भवति चेत् अस्य ते पुरुषाः कर्मभूताः भवन्ति। एवञ्च एतेषां पुरुषाणां कर्ता इत्यनेन यः अर्थः उक्तः स एव यस्य वा एतत् कर्म इत्यनेन विपरीतम् उक्तं। यो वै रामस्य पिता यस्य वा रामः पुत्रः इत्युच्यते चेत् एकैव खलु अभिप्रायः। इतिवद् उक्तम् इति कश्चित् शङ्केत, तं खण्डयितुम् इदम् उच्यते। तथा न, यस्य वा एतत् कर्म इत्युक्ते भवदुक्तरीत्या समानार्थकं चेत् वाक्यद्वयमपि समानार्थकं चेत् कर्मशब्देन पुरुषाणां ग्रहणं कर्तव्यं भविष्यति। तद् विलिङ्गसङ्ख्यत्वात् लिङ्गमपि विपरीतं संख्या अपि भिन्ना इति कृत्वा न शक्यते इति एकम्। अपि च पौनरुक्त्यञ्च भवति। किमर्थं तद् वक्तव्यं, पूर्वमेव उक्तं खलु। अतः किं कर्तव्यं, यस्य वा एतत् कर्म इत्यत्र अपुनरुक्तः अर्थः ग्राह्यः। तर्हि किं कर्तव्यम् इति वदति। पारिशेष्यात् प्रत्यक्षसन्निहितं जगत् सर्वं न जगत् सर्वनाम्ना एतच्छब्देन निर्दिश्यते। एतच्छब्देन सर्वनामरूपेण एतच्छब्देन एतत् यस्य कर्म यस्य एतत् इत्युक्ते सर्वं जगत् इत्यर्थः। इदानीं पौनरुक्त्यं नास्ति, एतच्छब्देन निर्दिश्यते। क्रियते इति च तदेव जगत्कर्म
क्रियते इति कर्म इत्युक्ते समस्तं जगत् इदानीं गृह्यते। ननु जगदपि अप्रकृतम् असंशब्दितं च इति। अप्रकृतम् अप्रकृतत्वात् असंशब्दितत्वात् च इत्युक्तं खलु पूर्वं। धर्माधर्मलक्षणस्य वा परिस्पन्दलक्षणस्य वा अत्र निर्देशो न कर्तव्यः। तयोः अन्यतरस्य अप्रकृतत्वात् असंशब्दितत्वात् च, नाम साक्षात् शब्देन विशिष्य तदेव उपस्थाप्यते इत्यत्र विनिगमकाभावात् च इत्यर्थः। यद्यपि रूढिरस्ति तर्हि कथम् असंशब्दितत्वं? शब्देन शब्द अप्रतिपाद्यत्वं खलु असंशब्दितत्वं। न तथा न, शब्देन अप्रतिपाद्यत्वात् इति वक्तव्यं। परिस्पन्दलक्षणस्य कर्मणः धर्माधर्माख्यस्य कर्मणश्च अदृष्टरूपस्य वा पदार्थस्य शब्देन अप्रतिपादितत्वात् इति भाष्यकारैरुक्तम्। अस्य कोऽर्थः मया पूर्वं नोक्तम्। इत्युक्ते अस्माकं का शङ्का भवति, पूर्वं किमुक्तं, कर्मशब्दस्य उभयत्र रूढिरस्ति इत्येव उक्तम्। उभयत्र रूढिरस्ति चेत् कथं तेन कर्मशब्देन अप्रतिपादितत्वं कथं? कर्मशब्देन प्रतिपादितत्वमेव खलु अस्ति इति चेत् तथा न। अत्रैव अयं न्यायः सूचितः इति। इत्युक्ते भाष्यकाराणाम् अयम् आशयः, यद्यपि रूढिरस्ति परन्तु तयोर्मध्ये किं ग्राह्यम् इत्यत्र नियामकं नास्ति खलु। उभयत्र रूढिरस्तु परन्तु उभयोर्मध्ये किं ग्राह्यम् इत्यत्र विनिगमनाविरहे अयं शब्दः किं परः इत्युक्ते न वक्तुं शक्यते। तथा जातम्। आम्, रूढौ सत्यामपि रूढिरस्ति चेदपि कर्मशब्देन परिस्पन्दः उच्यते इत्युक्ते किमर्थम् अदृष्टं न गृह्यते? अस्तु अदृष्टं गृह्यते इत्युक्ते तर्हि इदं किमर्थं न गृह्यते? उभयं गृह्यते इति वक्तव्यं। विनिगमनाविरहे सोऽपि एकः पक्षः अस्ति, परन्तु तदा अप्रकृतत्वं क्लेशं जनयति। अप्रकृतत्वं प्रकृतं तन्नास्ति। प्रकृतं किम्? अन्यदेव ब्रह्मैव प्रकृतं। ब्रह्मते ब्रवाणि इति आरब्धं वर्तते। अथवा एते पुरुषाः प्रकृताः, इदं द्वयं विशिष्य प्रकृतं नास्ति, तस्मात् तद्ग्रहणं नार्हति इत्येव आशयः उक्तः। इदानीं पृच्छति, समस्तं जगत् कर्मशब्देन गृह्यते इति वक्तव्यम्। क्षम्यताम्, अत्र प्रकृतं ब्रह्म इति न। अस्तु, ब्रह्म प्रकृतं भवति, कर्मशब्देन किं ग्राह्यमित्येव। कर्मशब्देन किं प्रकृतं ग्राह्यं? ब्रह्म तु कर्मशब्देन ब्रह्म तु यद्यपि प्रकृतं, सम्यगेव, ब्रह्म तु यद्यपि प्रकृतं परन्तु कर्मशब्देन ग्रहीतुं न शक्यते। योगेनापि न ग्रहीतुं शक्यते, रूढ्यापि ग्रहीतुं न शक्यते। क्रियते इति कर्म इति योगेनापि न शक्यते। ब्रह्मणि कर्मशब्दस्य रूढिर्नास्ति, तस्मादपि ग्रहीतुं न शक्यते। पुरुषाणां ग्रहणं तु, पुरुषास्तु प्रकृताः, आदित्यादिपुरुषाः, तेषां ग्रहणं सम्भवति वा इत्युक्ते कथञ्चित् सम्भवति। क्रियते इति कर्म इति व्युत्पत्त्या, परन्तु विलिङ्गसङ्ख्यत्वात् तदपि ग्रहीतुं न शक्यते इति जातं। ब्रह्म तु ग्रहीतुं शक्यते, तत्र नपुंसकलिङ्गमस्ति, एकत्वं वर्तते, कर्म इति सङ्गच्छते, परन्तु कर्मशब्दस्य तत्र रूढिर्वा योगो वा नास्ति। पुरुषाणां विलिङ्गसङ्ख्यत्वात् क्रियते इति कर्म इति यद्यपि योगम् अर्हन्ति ते पुरुषाः, आदित्यादिपुरुषाः, तथापि तेषां ग्रहणम् अत्र न शक्यते। तर्हि किं कर्तव्यं? जगत् समस्तं गृह्यतां, क्रियते इति व्युत्पत्त्या, क्रियते इति कर्म इति व्युत्पत्त्या समस्तं जगत् गृह्यताम् इत्युच्यते भवता। तदपि अप्रकृतम् असंशब्दितं च इति खलु। समस्तं जगदिदानीम् उपस्थितं वा अत्र? तस्य उपस्थापकं किमपि पदं नास्ति इति चेत् तद् पृच्छति, ननु जगदप्यप्रकृतम् असंशब्दितं च सत्यमेतत्, तथापि असति विशेषोपादाने साधारणेनार्थेन सन्निधानेन सन्निहित वस्तुमात्रस्य अयं निर्देश इति गम्यते, न विशिष्टस्य कस्यचित्। पश्यन्तु, विशिष्य कस्यचित् उपस्थापनं यदि न भवति तर्हि केनचित् कस्यचित् ग्रहणं कर्तव्यं खलु योगेन। तर्हि सामान्यस्य यद्यद् ग्रहीतुं शक्यते सर्वस्य ग्रहणं सम्भवति। विशिष्य मनुष्याः इत्युक्तं, कः मनुष्यः इति विशिष्य यदि ग्रहणं नास्ति तर्हि सर्वेषां ग्रहणं भवत्येव। मा हिंस्यात् सर्वाभूतानि, अत्र विशिष्य कस्यचित् निर्देशो वर्तते वा? किं भूतं विशिष्य नोक्तं?
इति सर्वपदमपि अस्ति मन्यतां सर्वपदं परित्यज्य पश्यन्तु तदा मा हिंस्यात् भूतानि कानि भूतानि इति नोक्तं हिंसायोग्यत्वं तर्हि घटपटादीनां ग्रहणं मास्तु प्राणिमात्रं तत्र उच्यते इति ज्ञायते पश्चात् अग्निशोमयहिंसादिवाक्येन सङ्कोचो भवतु अस्मात् वाक्यात् शाब्दबोधकाले किं भूतम् इति तु विशिष्य नोक्तं तर्हि सर्वं गृह्यते अत्र तु रूढ्या गृह्यते अत्र तु योगेन इति वक्तव्यं तावदेव अत्र योगेन गृहीतुं यद्यत् शक्यं क्रियते कृत्या विषयी क्रियते कृत्या उत्पाद्यते इति वा यौगिकार्थे प्रतीयमाने तत् समस्तं जगत् ग्रहीतुं शक्यते इति स्थिते तदेव गृह्यते विशिष्य शब्देन अनुपस्थापितत्वेपि समस्तस्य जगतः उपस्थापकं पदं यद्यपि नास्ति तथापि ग्रहीतुं शक्यते इत्यपि कश्चन न्यायः असति विशेषोपादाने साधारणेनार्थेन सन्निधानेन सन्निहितवचनस्तु अर्थेन सन्निधानेन सन्निहितवस्तुमात्रस्य अयं निर्देश इति गम्यते न विशिष्टस्य कस्यचित् विशेषसन्निधानाभावात् पूर्वत्र च जगदेकदेशभूतानां पुरुषाणां विशेषोपादानात् अविशेषितं जगदेव इह आदीयते इति गम्यते औपादीयते इति गम्यते एतदुक्तं भवति य एतेषां पुरुषाणां जगदेश एकदेशभूतानां कर्ता किम् अनेन विशेषेण यस्य कृत्स्नमेव जगत् अविशेषितं कर्म इति यथा अत्र गीतायां भगवतः वचनं तत्र अहम् अस्मि अत्र अस्मि इति किमुक्तेन तवार्जुन अशेषेण कृत्स्नम् इदं जगत् एकदेशेन स्थितम् इत्युच्यते खलु तद्वत् विष्टभ्याहम् इदं कृत्स्नम् एकांशेन स्थितो जगत् इत्युच्यते खलु तद्वत् यस्य वा नाम य एतेषां पुरुषाणां कर्ता अथवा किम् एतेषां पुरुषाणाम् इति किमर्थं समस्तं जगत् यस्य कर्म एवं इयम् उक्तिः योजनीया इति तात्पर्यार्थः आनीतः त्वया केचन पुरुषाः उक्ताः ते पुरुषाः न परमात्मानः किन्तु कः परमात्मा एतेषां त्वया उक्तानां पुरुषाणां यः कर्ता अथवा एतेषां पुरुषाणाम् इति किमर्थं समस्तस्य जगतः कर्ता इत्यर्थे यस्य वा एतत् कर्म समस्तं जगत् यस्य कर्म भवति सः वेदितव्यः इत्येवं वाक्यस्य आशयः इति तात्पर्यार्थः एतदुक्तं भवति य एतेषां पुरुषाणां जगदेकदेशभूतानां कर्ता किम् अनेन विशेषेण यस्य कृत्स्नमेव जगत् अशेषितं कर्म इति वा शब्दः एकदेशावच्छिन्न कर्तृत्वव्यावृत्त्यर्थः एकदेशस्यैव कर्तृत्वं परमात्मनः इति न किन्तु समस्तस्य जगतः इति एवं व्यावृत्त्यर्थः ये बालाकिना ब्रह्मत्वाभिमताः पुरुषाः कीर्तिताः तेषाम् अब्रह्मत्वख्यापनाय विशेषोपादानं तर्हि प्रश्नः एतेषां पुरुषाणां कर्ता इति किमर्थम् उक्तं यस्य वा एतत् कर्म इत्युक्ते एतेपि प्रविष्टाः खलु यस्य वा एतत् कर्म इत्येव वक्तव्यम् एतेषां पुरुषाणां कर्ता इति विशिष्योपादानं व्यर्थम् इति चेत् न व्यर्थम् तस्य पक्षस्य निराकरणाय उक्तं ते पुरुषाः ब्रह्मत्वेन भ्रान्ताः बालाकिना आदित्यादिदेवताविशेषाः एव परमात्मत्वेन तेन गृहीताः तेषां परमात्मत्वं नास्ति इति विशिष्य सः बोधनीयः खलु तदर्थं तदुपादानं तस्मात् व्यर्थं नास्ति एतम् असंशब्दितत्वं नाम साक्षात् जगद्वाचकेन शब्देन अनुपस्थापितत्वं रूढेन शब्देन रूढेन केनचित् कस्य अशब्दत्वात् उच्यते एवं न तत्र स्थितिरन्या तत्र सत्पदं वर्तते सत्पदस्य विशिष्य अचेतनप्रधाने रूढिर्नास्ति तथापि सत्पदं विद्यमानवस्तुपरं विद्यमानं नाम सृष्टेः पूर्वं विद्यमानवस्तु तत्र उच्यते इति ज्ञायते सत्पदस्य विद्यमानम् इत्यर्थे शक्तिः तत्र च उच्यमानं विद्यमानत्वं सृष्टेः पूर्वं विद्यमानत्वं सृष्टेः पूर्वं विद्यमानं किं भवति सृष्टिकारणमेव भवति एतावत्पर्यन्तं लभ्यते
सृष्टिकारणं तर्हि किम् इति विचार्यमाणे अनुमानेन यद् लभ्यते अचेतनप्रधानं तदेव अत्र ग्राह्यं तस्मात् सत्पदार्थः अचेतनप्रधानम् इति पूर्वपक्षिणा उक्तं। सिद्धान्तिना तु एतत् सर्वं सम्यक्, परन्तु तत्र वाक्यशेषो न घटते। चेतनत्वग्राहकः वाक्यशेषो वर्तते, अचेतनप्रधानस्य अचेतनत्वादेव तत्र सत्प्रतिपाद्यत्वं नास्ति इति निरूपणम्। अत्र इदानीं कर्मशब्देन किं ग्राह्यं क्रियते इति कर्म इति योगव्युत्पत्तिः प्रदर्शिता। यदि विशिष्य किञ्चित् उपस्थापितं स्यात् तर्हि तस्यैव ग्रहणं स्यात्। तथा तु नास्ति। एते पुरुषाः विशिष्य उपस्थापिताः, परन्तु ते इदानीं न ग्राह्याः कर्मशब्देन। तत् कारणमुक्तं। नास्ति, परन्तु अत्र विवक्षितं तदेव इति। शब्देन योगेन प्रतिपादितं चेदपि शब्दार्थ एव सम्यक्, योगेन प्रतिपादितं चेदपि शब्दार्थ एव सत्यम्। अतः असंशब्दितम् इत्यस्य अर्थविशेषः विशिष्य तद्वाचकेन पदेन रूढेन पदेन नोपस्थितमित्येव। संक्षेपेण वदामश्चेत् वाचकरूढेन पदेन अनुपस्थापितं। जगन्मात्रस्य उपस्थापकः रूढशब्दो नास्ति तावन्मात्रेण उक्तं। सम्यगेव तथैव योगेन तु उच्यते। एवं ब्राह्मणपरिव्राजकन्यायेन सामान्यविशेषाभ्यां जगतः कर्ता वेदितव्यतया उपदिश्यते। ब्राह्मणपरिव्राजकन्यायेन इत्युक्ते ब्राह्मणोऽपि परिव्राजकः न, परिव्राजकोऽपि ब्राह्मणः। तथा परिव्राजकोऽपि यद्यपि ब्राह्मणः, परन्तु ब्राह्मणानां भोजनम् अत्र, परिव्राजकानां तत्र। भो परिव्राजकाः ब्राह्मणान् भवन्ति वा इत्युक्ते भवन्तु, ब्राह्मणविशेषाः ते, ब्राह्मणेषु विशेषः इति कृत्वा तथा ग्रहणम्। एवं भेदेन व्यवहारस्तु लोके भवति। कञ्चन विशेषम् अवलम्ब्यापि भेदेन व्यवहारः लोके यथा भवति तथा अत्रापि यस्य वा एतत् कर्म इत्यनेन जगत्समस्तम् उच्यते चेत् एते पुरुषाः अपि उक्ताः, बालागिना उक्ताः आदित्यादिपुरुषाः अपि तत्र यस्य वा एतत् कर्म इत्यनेन सङ्गृहीता एव। तथापि ते विशिष्य किमर्थं निर्दिष्टाः इत्युक्ते निराकर्तव्यतया, व्यावर्त्यतया। सत्यं ब्रह्मत्वेन ग्रहीतुम् अयोग्यतया उपस्थापनीयाः ते इति कृत्वा ते विशिष्य गृहीताः इत्येव तदुक्तम्। एवं ब्राह्मणपरिव्राजकन्यायेन सामान्यविशेषाभ्यां जगतः कर्ता वेदितव्यतया उपदिश्यते। परमेश्वरस्य सर्वजगतः अत्र एतेषां पुरुषाणामपि अयं कर्ता भवति इति तस्य विशेषः। परमेश्वरस्य सर्वजगतः कर्ता सर्ववेदान्तेष्ववधारितः। तत्र सर्वजगतः कर्ता इति यत्र उच्यते तत्र कः ग्राह्यः इत्यत्र वेदान्तिनां संशयो न भवेत्। वेदान्तेषु सर्वत्र तदेव परमात्मना एव कर्तृत्वम् उक्तम् इत्यतः तत्र संशयो न कर्तव्यः इति परमात्मा एव अत्र उक्तः इति निर्णयो भवति इति समयः समाप्तः। अद्य समाप्य।